गणेशाय नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्यो नमः वेदाय नमः वेदपुरुषाय नमः हरिः ओम् ओम् अग्निमीळ ईळेऽग्निमग्निमीळे पुरोहितं पुरोहितमीळेऽग्निमग्निमीळे पुरोहितम् ईळे पुरोहितं पुरोहितमीळ ईळे पुरोहितं यज्ञस्य यज्ञस्य पुरोहितमीळ ईळे पुरोहितं यज्ञस्य पुरोहितं यज्ञस्य यज्ञस्य पुरोहितं पुरोहितं यज्ञस्य देवं देवं यज्ञस्य पुरोहितं पुरोहितं यज्ञस्य देवं पुरोहितमिति पुरोहितं यज्ञस्य देवं देवं यज्ञस्य यज्ञस्य देवमृत्विजा मृत्विजं देवं यज्ञस्य यज्ञस्य देवमृत्विजं देवमृत्विजा मृत्विजं देवं देवमृत्विजं ऋत्विजमित्यऋत्विजं होतारं रत्नधातमं रत्नधातमं होतारं होतारं रत्नधातमं रत्नधातममिति रत्नधातमम् अग्निः पूर्वेभिः पूर्वेभिरग्निरग्निः पूर्वेभिरर्षिभिर्ऋषिभिः पूर्वेभिरग्निरग्निः पूर्वेभिरर्षिभिः पूर्वेभिरर्षिभिर्ऋषिभिः पूर्वेभिः पूर्वेभिरर्षिभिरीड्य ईड्यां ऋषिभिः पूर्वेभिः पूर्वेभिरर्षिभिरीड्याः ऋषिभिरीड्य ईड्य ऋषिभिर्ऋषिभिरीड्यो नूतनैर्नूतनैरीड्य ऋषिभिर्ऋषिभिरीड्यो नूतनैः ऋषिभिरित्यऋषिभिः ईड्यो नूतनैर्नूतनैरीड्य ईड्यो नूतनैरुतोतनूतनैरीड्य ईड्यो नूतनैरुता नूतनैरुतोतनूतनैर्नूतनैरुता उतेत्युता सदेवान् देवान् सदेवां एहेहा देवान् सदेवां एहा देवां एहेहा देवान् देवां एह वक्षति वक्षति हा देवान् देवां एह वक्षति एहा इह वक्षति वक्षति हेह वक्षति वक्षतीति वक्षति